सैनिकाः। के सैनिकाः? ते सैनिकाः। के आरक्षकाः? ते आरक्षकाः। उत्तमम्। के सैनिकाः? ते सैनिकाः। हाँ, ते सैनिकाः। एते एते बालकाः। एते बालकाः। ते सैनिकाः। ते सैनिकाः। एते बालकाः। के बालकाः? एते बालकाः। उत्तमम्। कः सैनिकः? एषः सैनिकः। एते सैनिकाः। के सैनिकाः? एते सैनिकाः। शिक्षकाः। ते शिक्षकाः। सैनिकाः। एते सैनिकाः। उत्तमम्। कः देशभक्तः? एषः देशभक्तः। उत्तमम्। एते देशभक्ताः। एते देशभक्ताः। कः क्रीडाकारः? एषः क्रीडाकारः। उत्तमम्। के क्रीडाकाराः? एते क्रीडाकाराः। उत्तमम्। के गायकाः? एते गायकाः। उत्तमम्। के नर्तकाः? एते नर्तकाः। उत्तमम्। के आसन्दाः? एते आसन्दाः। उत्तमम्। के चषकाः? एते चषकाः। उत्तमम्। के स्यूताः? एते स्यूताः। उत्तमम्। के वृक्षाः? एते वृक्षाः। उत्तमम्। के वैद्याः? एते वैद्याः। उत्तमम्। समीचीनं। वाक्यं वदति वा? उत्तमम्। आ, ते सैनिकाः। उत्तमम्। एते आरक्षकाः। उत्तमम्। एते वैद्याः। mhm, एते गायकाः। उत्तमम्। एते शिक्षकाः। उत्तमम्। एते छात्राः। समीचीनम्। एते नर्तकाः। उत्तमम्। एते वैद्याः। उत्तमम्। एते आरक्षकाः। सम्यक्। समीचीनम्।